श्रीवाराही अष्टोत्तरशतनामावळी ॐ वराहवदनायै नमः ॐ वाराह्यै नमः ॐ वररूपिण्यै नमः ॐ क्रोडाननाय नमः ॐ कोलमुख्यै नमः ॐ जगदम्बायै नमः ॐ तारुण्यै नमः ॐ विश्वेश्वर्यै नमः ॐ शङ्खिन्यै नमः ॐ चक्रिन्यै नमः ॐ खड्गशूलगदाहस्तायै नमः ॐ मुसलधारिण्यै नमः ॐ हलसकादिसमायुक्तायै नमः ॐ भक्तानाम् अभयप्रदायै नमः ॐ इष्टार्धदायिन्यै नमः ॐ घोरायै नमः ॐ महाघोरायै नमः ॐ महामायायै नमः ॐ वार्ताल्यै नमः ॐ जगदीश्वर्यै नमः ॐ अन्धे अन्धिन्यै नमः ॐ रुन्धे रुन्धिन्यै नमः ॐ जम्भे जम्भिन्यै नमः ॐ मोहे मोहिन्यै नमः ॐ स्तम्भे स्तम्भिन्यै नमः देवेश्व्यै नमः ॐ शत्रुनासिन्यै नमः ॐ अष्टभुजायै नमः ॐ चतुर्हस्तायै नमः ॐ उन्मत्तभैरवाङ्कस्थाय नमः ॐ कपिललोजनायै नमः ॐ पञ्चम्यै नमः ॐ लोकेश्यै नमः ॐ नीलमणिप्रभायै नमः ॐ अञ्जनाद्रिप्रतीकाशाय नमः ॐ सिंहारूढायै नमः ॐ त्रिलोचनायै नमः ॐ श्यामलायै नमः ॐ परमायै नमः ॐ ईशान्यै नमः ॐ नीलायै नमः ॐ इन्दिवरसन्निभाय नमः ॐ घनस्तनसमुपेताय नमः ॐ कपिलाय नमः ॐ कलात्मिकाय नमः ॐ अम्बिकाय नमः ॐ जगद्धारिण्यै नमः ॐ भक्तोपद्रवनासिन्यै नमः ॐ सुगुणाय नमः ॐ निष्कलाय नमः ॐ विद्याय नमः ॐ नित्याय नमः ॐ विश्ववसङ्कर्यै नमः ॐ महारूपाय नमः ॐ महेश्वर्यै नमः ॐ महेन्द्रितायै नमः ॐ विश्वव्यापिन्यै नमः ॐ देव्यै नमः ॐ पशूनाम् अभयङ्कर्यै नमः ॐ कालिकायै नमः ॐ भयदायै नमः ॐ बलिमांसमहाप्रियायै नमः ॐ जयभैरव्यै नमः ॐ कृष्णाय <Celtic> नमः ॐ परमेश्वरवल्लभाय नमः ॐ सुधायै नमः ॐ स्तुत्यै नमः ॐ सुरेशान्यै नमः ॐ ब्रह्मादिवरदायिन्यै नमः ॐ स्वरूपिण्यै नमः ॐ सुराणाम् अभयप्रदायै नमः ॐ वराहदेहसम्भूताय नमः ॐ श्रोणीवारालसे नमः ॐ क्रोधिन्यै नमः ॐ नीलास्यायै नमः ॐ शुभदायै नमः ॐ अशुभवारिण्यै नमः ॐ शत्रूणां वाक्स्तम्भनकारिण्यै नमः ॐ शत्रूणां गतिस्तम्भनकारिण्यै नमः ॐ शत्रूणां मतिस्तम्भनकारिण्यै नमः ॐ शत्रूणाम् अक्षिस्तम्भनकारिण्यै नमः ॐ शत्रूणां मुखस्तम्भिन्यै नमः ॐ शत्रूणां जिह्वास्तम्भिन्यै नमः ॐ शत्रूणां निग्रहकारिण्यै नमः ॐ शिष्टानुग्रहकारिण्यै नमः ॐ सर्वशत्रुक्षयङ्कर्यै नमः ॐ सर्वशत्रुसाधनकारिण्यै नमः ॐ सर्वशत्रुविद्वेषणकारिण्यै नमः ॐ भैरवीप्रियायै नमः ॐ मन्त्रात्मिकायै नमः ॐ यन्त्ररूपायै नमः ॐ तन्त्ररूपिण्यै नमः ॐ पीठात्मिकायै नमः ॐ देवदेव्यै नमः ॐ श्रेयस्कर्यै नमः ॐ चिन्तितार्थप्रदायिन्यै नमः ॐ भक्तालक्ष्मीविनाशिन्यै नमः ॐ सम्पत्प्रदायै नमः ॐ सौख्यकारिण्यै नमः ॐ बाहुवाराह्यै नमः ॐ स्वप्नवाराह्यै नमः ॐ भगवत्यै नमः ॐ ईश्वर्यै नमः ॐ सर्वाराध्यायै नमः ॐ सर्वमयायै नमः ॐ सर्वलोकात्मिकायै नमः ॐ महिषासनायै नमः ॐ बृहद्वाराह्यै नमः इति श्रीवाराह्यष्टोत्तरशतनामावळिः ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి అలాగే ఈ వీడియోనైతే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి అండ్ మీరు కూడా తప్పకుండా లైక్ చేయండి